श्रीगुरुभ्यो नमः। यत्कृपालेशमात्रेण पुरुषार्थचतुष्टयं प्राप्यते तमहं वन्दे गोविन्दं भक्तवत्सलम् अनन्तगुणसम्पन्नं भजनप्रेमानन्दरूपिणम्। प्रकरणविचारः समाप्तः। सम्प्रति प्रकरणप्राबल्यं द्रष्टव्यम्। प्रकरणं कुतः प्रबलम्? स्थानादिप्रमाणापेक्षया प्रकरणं प्रबलम् इत्युक्ते आदिशब्देन समाख्यायाः ग्रहणम्। एवं स्थानापेक्षया समाख्यायाः अपेक्षया प्रकरणं प्रबलम् इति निरूपणं क्रियते। तदिदं स्थानादिप्रमाणात् बलवत् अर्थः उक्तः। यत्र हि स्थानादङ्गत्वं तत्र अन्यतरस्य प्रकारान्तरेण निराकाङ्क्षत्वम्। यत्र हि स्थानादङ्गत्वं स्थानप्रमाणेन यत्र अंगाङ्गिभावः बोध्यते तत्र अन्यतरस्य नाम अन्यतरं तरप्रत्ययः कदा भवति इत्युक्ते द्वयोर्मध्ये एकम् इत्यत्र तरप्रत्ययः, बहूनां मध्ये एकम् इत्यत्र समप्रत्ययः, अन्यतमम् अन्यतरम् अन्यतरस्य। तर्हि अत्र अन्यतरं नाम किम्? साध्याकाङ्क्षा वा? साध्याकाङ्क्षायाः अतिरिक्त आकाङ्क्षा अस्ति वा? प्रधानस्य वा आकाङ्क्षा, अङ्गस्य वा आकाङ्क्षा? तत्रापि किं वक्तव्यं? प्रधानस्य आकाङ्क्षा कथं शान्ता? प्रकृतितः अङ्गानि अतिदिश्यन्ते, तद्वारा एव आकाङ्क्षा शान्ता भवति। तर्हि प्रधानस्य आकाङ्क्षा शान्ता। तर्हि अन्यतरपदेन किं स्वीकर्तव्यं? प्रधानस्य आकाङ्क्षा शान्ता भवति। परन्तु नूतनम् अङ्गम् अपूर्वम् अङ्गं यदस्ति तस्य आकाङ्क्षा शान्ता खलु। यद्यपि अन्यतरम् इति दत्तं ग्रन्थे, एकम् इत्येव स्वीकर्तव्यं। कुतः इत्युक्ते प्रधानस्य आकाङ्क्षा यदा अस्ति तदा अङ्गानामपि आकाङ्क्षा अस्ति। नूतन अङ्गानामपि आकाङ्क्षा, तर्हि उभय आकाङ्क्षा भवति स्म। पूर्वं प्रकरणनिरूपणावसरे प्रधानस्यापि आकाङ्क्षा भवति अङ्गविषये, अङ्गस्यापि आकाङ्क्षा अस्ति प्रधानविषये नाम साध्यविषये। एवम् एकत्र इति कर्तव्यतांशे आकाङ्क्षा, एकत्र साध्यांशे आकाङ्क्षा। परन्तु किं भवति इत्युक्ते प्रधानस्य आकाङ्क्षा शान्ता भवति। तर्हि अन्यतरपदेन यद्यपि द्वयोर्मध्ये एकम् इत्यर्थः, तथापि प्रधानस्य आकाङ्क्षा शान्ता, अन्यतरपदेन केवलम् अङ्गानां ग्रहणं कर्तव्यम्। न च साकाङ्क्षं निराकाङ्क्षेण सम्बद्धुं योग्यं विना आकाङ्क्षोत्थापनेन। स्थानप्रमाणेन यदा विनियोगः क्रियते तत्र एकत्रैव आकाङ्क्षा अस्ति। आकाङ्क्षा द्वयापेक्षया अन्यतराकाङ्क्षा दुर्बला भवति। लोके दृष्टान्तः अस्ति, द्विबद्धं सुबद्धं। द्वारं बन्धनेन द्वारम् आकाङ्क्षा अस्ति खलु, तर्हि तत् प्रबलम्। यदा आटो जनाः किं करोति, आटो पूरितं भवति चेत् सः किं करोति, तस्य आकाङ्क्षा नास्ति। कदाचित् किं भवति, बेङ्गलूरु इत्यादिषु बहु दृष्टम्, आटो जनं पृच्छामश्चेत् अहम् अस्मिन् मार्गे नागच्छामि इति वदति। अयं मार्गश्चेत् आगच्छामि, अयं मार्गश्चेत् नागच्छामि इति वदति। तदा किं कर्तव्यम् अस्माभिः? तस्य आकाङ्क्षा नास्ति, सामान्यजनस्य आकाङ्क्षा अस्ति। तर्हि आटो जनस्य आकाङ्क्षा उत्थापनीया। गच्छतु, तत्र जनाः अपि लभ्यन्ते, अस्मिन् मार्गे गम्यते। अर्थवादः वक्तव्यः, प्रशंसा कर्तव्या, हि उत्पादनीया। एवम् आकाङ्क्षा कदाचित् उत्थापनीया भवति खलु। एवं स्थानप्रमाणेन यदा विनियोगः कर्तव्यः, अन्यतराकाङ्क्षया किं भवति, अन्यतराकाङ्क्षा अस्ति चेदपि किं शान्ता न भवति अन्वयं विना। यावत्पर्यन्तं प्रधानेन साकम् अन्वयः न क्रियते तावत्पर्यन्तम् आकाङ्क्षा शान्ता न भवति।
तर्हि किम् अन्यस्य आकांक्षा उत्थापनीया। अन्यतराकांक्षया एव अन्यतराकांक्षया यावत् उभयाकांक्षारूपप्रकरणकल्पनद्वारा वाक्यादि कल्पयितुम् आरभ्यते झटिति तावत् प्रकरणेन वाक्यमिदं कल्पयित्वा विनियोगः क्रियते इति स्थानात् प्रकरणस्य बलीयस्त्वम्। क्या दृष्टम् एतत्? अतः एव विदेवनादयः धर्माः अभिषेचनीयसन्निधौ पठिताः अपि न अभिषेचनीयस्य अङ्गम्। अभिषेचनीयम् इति अङ्गं न भवति विदेवनादिकम्। किमर्थम्? अन्यतराकाङ्क्षा प्रमाणम् इत्यतः। तेषां तदङ्गत्वं भवत् स्थानात् भवेत् न तु प्रकरणात्। तदङ्गत्वं नाम तेषाम् इति पदेन किं स्वीकर्तव्यम्? विदेवनादीनां तदङ्गत्वम् अभिषेचनीयाङ्गत्वम् यदि भवति केन प्रमाणेन भवति? स्थानात् भवेत्, अन्यतराकाङ्क्षया भवेत्, न तु प्रकरणात्। प्रकरणं तु नास्ति तत्। किमर्थं? प्रधानस्य आकाङ्क्षा शान्ता, अभिषेचनीयस्य आकाङ्क्षा शान्ता। अभिषेचनीयस्य अव्यक्तचोदनाचोदितत्वेन ज्योतिष्ठोमविकारत्वात्। अभिषेचनीयः नाम कश्चन सोमयागः, विकृतिविशेषः। तत्र किमस्ति? अव्यक्तचोदनाचोदितत्वेन। अव्यक्तत्वं नाम चोदितदेवताराहित्यं, स्वार्थतया स्वनिमित्तं देवताभावः। देवताभावो नाम स्वार्थतया देवतायाः विधानं नास्ति इति। सुतरां देवता नास्ति इति नास्ति। तो हि ऐन्द्रवायवं गृह्णाति, मैत्रावरणं गृह्णाति, आश्विनं गृह्णाति इत्यादि वाक्यैः देवताः समर्प्यन्ते। यद्यपि ग्रहणोद्देशेन देवता, यागप्रचारार्थं देवता, सा देवता सोमयागीय देवता भवति। तर्हि देवता तो अस्ति, परन्तु स्वार्थतया देवतायाः विधानं नास्ति। यथा स्पष्टतया ज्ञातुं शक्यते, यदाग्नेयो अष्टाकपालो अमावास्यायां पौर्णमास्याञ्च अच्युतो भवति इत्यत्र यदाग्नेयः इति पदेनैव अग्निदेवता बोधिता। तर्हि आग्नेययागं प्रति स्वार्थतया अग्निदेवता विहिता, चोदिता, विहिता खलु। अव्यक्तचोदनाचोदितत्वेन ज्योतिष्ठोमविकारत्वात्। ज्योतिष्ठोमं प्रति विकारो भवति। किमर्थं ज्योतिष्ठोमं प्रति विकारः? विकारो नाम ज्योतिष्ठोमस्य विकृतिः। ज्योतिष्ठोमः प्रकृतिः, अभिषेचनीयः विकृतिः। किमर्थं? तादृशमस्ति। यदा अतिदेशः क्रियते, विकृतिभावः यदा चिन्त्यते, तदा किं द्रष्टव्यं? तादृशं द्रष्टव्यम्। अधिकं सादृश्यं कुत्र लभ्यते इति दृष्ट्वा प्रकृतिः चिन्तनीया भवति। ज्योतिष्ठोमविकारत्वात् प्राकृतौ एव धर्मैः निराकाङ्क्षत्वात्। प्राकृतैः धर्मैः, प्रकृतिः सोमयागः, सोमयागीय अंगैः धर्मैः निराकाङ्क्षत्वम्, अभिषेचनीयस्य निराकाङ्क्षत्वम्। अभिषेचनीयस्य निराकाङ्क्षत्वं नाम ईषत् कष्टं। तर्हि किं वक्तव्यम्? अभिषेचनीयः निराकाङ्क्षः, साकाङ्क्षो नास्ति। किन्तु प्रकरणात् राजसूयाङ्गं, प्रकरणप्रमाणेन विदेवनादिकं राजसूयं प्रति अङ्गं भवति। एतावत्पर्यन्तं ह्यः दृष्टम्। ननु राजा राजसूयेन स्वराज्यकामो यजेत इत्यत्र राजसूयशब्दः तावत् नामधेयत्वात् आख्यातपरतन्त्रः, यत्र आख्यातं तत्रैव प्रवर्तते। इदानीं राजसूययागविषये ह्यः उक्तम्। इदानीं पश्यामः, राजसूय नाम किं? राजसूयः सर्वेषां यागानां समूहरूपः। राजसूययागः इत्युक्ते सर्वेषां यागानां समूहः भवति। तिथिः अस्ति, यागः अस्ति, सोमयागाः सन्ति खलु। सर्वेषां समूहः, ग्रूप्। केवलम् एकः यागः नास्ति। अग्निहोत्रम् इत्युक्ते किम्? एकः यागः, यागानां समूहो नास्ति। दर्शपूर्णमासयागः इत्युक्ते किम्? यागानां समूहः, परन्तु केवलं यागाः सन्ति। तत् आग्नेयादि यागाः षट् सन्ति, केवलं यागाः। यागसमूहत्वमस्ति। अग्निहोत्रापेक्षया वैलक्षण्यमस्ति दर्शपूर्णमासयोः।
परन्तु तत्र किं केवलं यागाः सन्ति, परन्तु अत्र किं तिरपि अस्ति, यागः अपि अस्ति, सोमयागोऽपि अस्ति। इति अस्य वैलक्षण्यमस्ति। केवल यागसमूहमात्रं नास्ति, विलक्षणयागाः सन्ति। अत्र राजा राजसूयेन स्वराज्यकामो यजेत इति वाक्यं। राजा नाम क्षत्रियः। क्षत्रियः किं करोति? यदि स्वराज्यं कामयते तर्हि तेन किं कर्तव्यं? राजसूययागः कर्तव्यः। राजसूययागः इत्युक्ते किम्? इत्युक्ते चिह्नं किम् इतस्ततः जातं, यजेतपर्यन्तं चिह्नमस्ति इति चिन्त्यताम्। राजसूयपदस्य अर्थः कः इत्युक्ते आख्यातपदम्, आख्यातपरतन्त्रम् इति शब्दः आगतः। अत्र आख्यातं नाम आख्यातप्रत्ययः इति नास्ति, धातुः इति। यजि धातुः, यजि धातुः यमर्थं ब्रूते सः अर्थः राजसूयस्य भवति। स्वार्थबोधनार्थं स्वस्मिन् शक्तिर्नास्ति खलु, अन्यम् आश्रित्य तिष्ठति। राजसूयपदम् आख्यातम् आश्रित्य तिष्ठति, स्वार्थबोधने शक्तिर्नास्ति। इदानीं पुस्तकम् इति पदमस्ति, साक्षात् एतादृशम् अर्थं बोधयति, एतादृशं पुस्तकं बोधयति खलु, अन्यस्य अपेक्षा नास्ति। आसन्दः इति उच्यमाने अन्यस्य अपेक्षा नास्ति। स्वार्थकथनार्थं स्वस्मिन् शक्तिरस्ति, परन्तु राजसूयपदस्य किम् इत्युक्ते स्वार्थबोधनार्थं स्वस्मिन्नेव शक्तिर्नास्ति। तर्हि किं करोति? आख्यातम् आश्रित्य तिष्ठति। आख्यातं नाम यजि धातुः। तर्हि यजि धातुः यमर्थं ब्रूते तमर्थं वदति राजसूयशब्दः। तर्हि यजेतपदं किं वदति इत्युक्ते सोमयागं वदति, इष्टिं वदति, पशुयागं वदति। अत्र PDF करणसमये इतस्ततः जातं, यागपर्यन्तमस्ति चिह्नं। यागं किं वदति? सोमयागं वदति, इष्टिं वदति, पशुयागं वदति। तर्हि राजसूयपदस्यापि स एव अर्थः। सोमयागः अर्थः, इष्टिः अर्थः, अनन्तरं पशुयागः अर्थः। तदेव उक्तम् आख्यातपरतन्त्रम्। ननु राजा राजसूयेन स्वराज्यकामो यजेत इत्यत्र राजसूयशब्दः तावत् नामधेयत्वात्। राजसूयपदं किं? नामधेयं। नामधेयं नाम किं? किं भवतः नामधेयं? किं भवत्याः नामधेयं? नामधेयं नाम नाम कस्य नाम? यागादीनां नाम। नामधेयत्वात् आख्यातपरतन्त्रः। राजसूयशब्दः आख्यातपरतन्त्रः। यत्र आख्यातं तत्रैव वर्तते, प्रवर्तते। आख्यातं यमर्थं ब्रूते तमर्थमेव वदति राजसूयशब्दः। न च दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यत्र यथा दर्शपूर्णमासपदं नामधेयम् अपि न आख्यातपरतन्त्रम्। तर्हि अन्यत्र नामधेयं कुत्र दृष्टं? राजसूयशब्दः नामधेयं, राजसूयः इति नामधेयम्। अन्यत्र नामधेयं नास्ति वा? अथवा सर्वत्र नामधेयम् इत्युक्ते एवमेव भवति वा? यजि धातुः यमर्थं वदति तमर्थमेव नामधेयं वदति वा इत्युक्ते नास्ति। दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति एकं पदमस्ति, एकं वाक्यं। तत्र दर्शपूर्णमासाभ्याम् इति एकं पदं। तत् किं? नामधेयं, यागस्य नाम। आग्नेयादि षड्यागाः सन्ति, षण्णां यागानां नामधेयं भवति, नाम भवति दर्शपूर्णमासौ। एतत् नामधेयमेव। यथा राजसूयशब्दः नामधेयं तथा दर्शपूर्णमासाभ्यां दर्शपूर्णमासौ इति नामधेयं। तर्हि तत्रापि यजेत इति पदमस्ति, राजसूयवाक्येपि यजेत पदमस्ति। यजेत इति पदमस्ति चेत् यजेत पदं यम् अर्थं ब्रूते तमर्थमेव नामधेयं वदति वा इत्युक्ते अत्र प्रकृते नास्ति। दर्शपूर्णमासाभ्याम् इत्यत्र तु न। किमर्थं?
न च दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यत्र यथा दर्शपूर्णमासपदं नामधेयमपि न आख्यातपरतन्त्रम्। नामधेयं भवति चेदपि आख्यातं धातुः यमर्थं ब्रूते तमर्थं दर्शपूर्णमासौ इति पदं न वदति। नाम वैलक्षण्यम् आगतं। तर्हि सर्वाण्यपि नामधेयानि आख्यातपरतन्त्राणि न भवन्ति। कानिचित् भवन्ति, कानिचित् न भवन्ति। तत्र हि यजेत इति आख्यातम् अविशेषात् सर्वानेव प्रकृतान् आग्नेयादीन् प्रयाजादीन् च अभिधातुं समर्थम्। आख्यातपरतन्त्रं भवति चेत् किं भवति? यजेत इति आख्यातमस्ति इति धातुः खलु। तद् कं कम् अर्थं वदति? सर्वान् अपि यागान् वदति। दर्शपूर्णमासप्रकरणे ये यागाः विहिताः सन्ति तान् सर्वान् वदति। के यागाः विहिताः? आग्नेयादियागाः विहिताः। तावदेव वा? नास्ति। प्रयाजादयः विहिताः। समिधो यजति, तत्रापि यजति पदमस्ति। एवं यजति पदेन साकं समभिव्याहारः येषां वाक्यानाम् अस्ति सर्वेषां ग्रहणं। तद्वाक्येन येषां विधानमस्ति, येषां कर्मणां विधानमस्ति, तेषां सर्वेषां ग्रहणं। तर्हि किं जातम् इदानीम्? आग्नेयादीनां ग्रहणं, प्रयाजादीनाम् अङ्गानामपि ग्रहणं, प्रधानानां ग्रहणम्, अङ्गानामपि ग्रहणम्। आख्यातपरतन्त्रं चेत् एवं भवति स्म। तर्हि दर्शपूर्णमासपदेन किं स्वीकर्तव्यम्? आख्यातपरतन्त्रत्वं दर्शपूर्णमासयोः चेत् किं स्वीकर्तव्यम्? आग्नेयादि प्रधानयागाः स्वीकर्तव्याः, अनन्तरम् अङ्गाश्च स्वीकर्तव्याः। सर्वे स्वीकर्तव्याः भवन्ति। प्रकरणे विहिताः यागाः सर्वे, अङ्गयागो वा भवतु, प्रधानयागो वा भवतु, सर्वे स्वीकर्तव्याः भवन्ति। तत्र नाम दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यत्र। हि नाम निश्चयेन यजेत इति आख्यातम्। आख्यातं नाम यदि धातुः स्वीकर्तव्यः अथवा आख्यातान्तम् इति स्वीक्रियते। आख्यातान्तं पदं वस्तुतः धातुः इति आख्यातशब्दस्य अत्र अर्थः। अविशेषात्, विशेषो नास्ति। आग्नेयादिषु केवलं विशेषः अस्ति वा? इमे एव यागाः इति अस्ति वा? प्रयाजादयः अपि यागाः, तर्हि विशेषो नास्ति एतेषाम्। इमे अपि यागाः, प्रयाजादयः अपि यागाः सन्ति। अविशेषात् सर्वानेव प्रकृतान्, प्रकृतान् नाम प्रकरणे विद्यमानान् सर्वान्, आग्नेयादीन् प्रयाजादीन् च अभिधातुं समर्थम्। तत्पदं समर्थमस्ति। पदस्य सामर्थ्यमस्ति, शक्तिरस्ति। का शक्तिः? आग्नेयादीन् प्रयाजादीन् च अभिधातुं, वक्तुं, कथयितुं खलु सामर्थ्यमस्ति। दर्शपूर्णमासपदं तु आग्नेयादीन् एव वदति, न सर्वान्। परन्तु सिद्धान्तः कः? दर्शपूर्णमासपदं केवलम् आग्नेयादीन् वदति। ये षड्यागाः सन्ति तान् एव वदति, प्रयाजादिकं न वदति। किमर्थम्? आख्यातपरतन्त्रं नास्ति। यजेत इति पदं यमर्थं ब्रूते तमर्थं न वदति, नाम धातुम् आश्रित्य न तिष्ठति। तथा राजसूयपदमपि किन्न स्यात् इति वाच्यम्। इदानीं प्रश्नः क्रियते। समानता अस्ति। तत्रापि राजसूयशब्दः नामधेयम्, अत्र दर्शपूर्णमासाभ्याम् इति नामधेयम्। स्वराज्यकामः इति फलं समर्पयति, स्वर्गकामः इति अत्र फलं समर्पयति। तत्रापि यजेत इति पदम्, अत्रापि यजेत इति पदम्, साम्यम् अस्ति। तदपि अधिकारविधिः, अयमपि अधिकारविधिः, समानता अस्ति, वैलक्षण्यं किमपि नास्ति। तर्हि आख्यातपरतन्त्रम् इति तत्र किमर्थं स्वीक्रियते, दर्शपूर्णमासाभ्याम् इत्यत्र किमर्थं न इति प्रश्नः भवति। तथा नाम दर्शपूर्णमासाभ्याम् इतिवत्, दर्शपूर्णमासपदवत्। राजसूयपदमपि किन्न स्यात्। राजसूयपदं किमर्थं
स्वार्थं किमर्थं न वदति स्वशक्त्या अन्यम् आश्रित्य किमर्थं तिष्ठति। तदर्थम् उत्तरं दीयते प्रसिद्धेन हि पदेन अप्रसिद्धं निर्णीयते। प्रसिद्धपदस्य आश्रयेण अप्रसिद्धपदस्य अर्थः वक्तुं ज्ञातुं शक्यते। प्रसिद्धपदं किं तर्हि यजेत इति पदं बहुधा श्रुतं। यजेत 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 इति श्रुतं खलु। तत् प्रसिद्धं त्यागं वदति, त्यागभावनां सूचयति। दर्शपूर्णमासपदं किं प्रसिद्धं व्युत्पन्नम्, अतः तदर्थः ज्ञायते। राजसूयपदं किम् अप्रसिद्धम् अव्युत्पन्नम्, अतः निर्णयः। कदाचित् किं भवति, अस्माकं बहु इंग्लिश् अभ्यासः न भवति खलु। कश्चित् वाक्यप्रयोगं करोति, तदा तत् श्रुत्वा अस्माभिः किं क्रियते, ईश्वास् इत्यादीनां किं हि शी इत्यादीनां किं प्रसिद्धपदानि इत्यादिकं तत्पदसमभिव्याहारेण मध्ये विद्यमानस्य अप्रसिद्धपदस्यापि अर्थः अस्माभिः एवं स्यात् इति खलु। कदाचित् लोके भवति एवम्। एवमेव अप्रसिद्धपदं किं राजसूयपदम्, अन्य सर्वं ज्ञायते। स्वराज्यकामः स्वराज्यफलं यजेत यागभावना इत्यादिकं सर्वं ज्ञायते, राजा क्षत्रियः। परन्तु राजसूयपदस्य अर्थः कः इति, केवलम् एकस्य पदस्य अर्थः कः इति न ज्ञायते। अग्रे गम्यताम्। अनन्तरं श्लोकः अस्ति, पदम् अज्ञातसन्दिग्धं प्रसिद्धैः अपृथक् श्रुति निर्णीयते निरूढन्तु न स्वार्थात् अपनीयते इति श्लोकः। किमस्ति, पदम् अज्ञातं संदिग्धम्, अज्ञातं यत् पदमस्ति संदिग्धम्, अज्ञातं नाम न ज्ञातम् अज्ञातं नाम तस्य अर्थः न ज्ञायते, अप्रसिद्धार्थकः, अप्रसिद्धार्थकः शब्दः। अनन्तरं संदिग्धं संशयग्रस्थं, संशयग्रस्तं नाम संशयस्य लक्षणं किमुक्तं, तर्कसङ्ग्रहे संशयस्य लक्षणम् उक्तं खलु। कति कोटयः भवन्ति, कोटिद्वयं भवति वा, एका कोटिः भवति वा, तद्वा एतद्वा इति संशयो भवति खलु। कोटिद्वयं भवति न्यूनातिन्यूनं खलु। तर्हि किं संशयः इत्युक्ते अयमर्थो वा अयमर्थो वा इति कदाचित् संशयः। एवं संशयग्रस्तं यत् पदं नाम पदद्वयं स्वीकृतम्, अज्ञातं पदं संदिग्धं पदं द्वयं स्वीकृतं। तादृशपदानाम् अर्थनिर्णयः कथं क्रियते, प्रसिद्धैः अपृथक् श्रुति, न पृथक् अपृथक्। श्रुतिः नाम श्रुति नाम श्रवणं, पृथक् श्रवणं नास्ति चेत् केन पदेन, प्रसिद्धपदेन खलु। सिद्धपदैः यदा समभिव्याहारो दृश्यते, मिलित्वा कथनं यत्र विद्यते, कस्य पदस्य, संशयग्रस्तस्य पदस्य। अथवा अप्रसिद्धपदानि बहूनि सन्ति इति चिन्त्यताम्, तदा अयं न्यायः न सहकरोति खलु। केवलम् एकं पदं निर्णीतार्थकं, सर्वाण्यपि तदतिरिक्तानि सर्वाणि पदानि अनिर्णीतार्थकानि इत्युक्ते तदा निर्णयो न भवति। किमर्थं, बहूनि पदानि सन्ति। तर्हि किं स्वीकर्तव्यम्, अत्र एकं पदं स्वीक्रियताम्। पदद्वयं चेदपि कदाचित् संशयः स्यात्, अस्य पदस्य अयमर्थो वा अस्य पदस्य अयमर्थो वा। सर्वाण्यपि पदानि यत्र निर्णीतार्थकानि, केवलम् एकं पदम् एकस्य पदस्य अर्थनिर्णयो न जातश्चेत् तदा अयं न्यायः भवति। निर्णीयते, किं निर्णीयते, अर्थनिर्णयः क्रियते, अर्थः निर्णीयते। संशयग्रस्तस्य पदस्य अर्थः कः इति निर्णीयते, एवं अज्ञातपदस्य अर्थः कः इति निर्णीयते। उदाहरणं किम्, जैमिन् न्यायमाला इति ग्रन्थः दृष्टो वा, श्रुतः वा, जैमिनीयन् न्यायमाला।
इति कश्चन ग्रन्थः। तस्मिन् ग्रन्थे एतद् उदाहरणं दत्तं। प्रभिन्नकमलोदरे मधूनि मधुकरः पिबति। इदानीं मधुकरशब्दस्य अर्थः न ज्ञायते इति चिन्त्यते, अन्यत् सर्वं ज्ञायते। किं प्रभिन्नं, विकसितं, कमलं, कमलं नाम तादृशं पुष्पं खलु। कमलस्य उदरे मध्यभागे मधुकरः किं करोति? मधूनि पिबति। मधु नाम हनी। मधु किं करोति? पिबति। मधुकरशब्दस्य अर्थः न ज्ञायते। अनन्तरं किं चिन्तनीयं? सर्वेषां पदानां प्रसिद्धपदानां समभिव्याहारो अस्ति। केवलं मधुकरः इति पदम् अनिर्णीतार्थकं। तस्य पदस्य अर्थः न निर्णीतः, अप्रसिद्धं पदं। तदा किं स्वीक्रियते? एतादृशपदसमभिव्याहारात् मधुकरः इति अयं भ्रमरः इति स्वीक्रियते खलु। प्रसिद्धपदसमभिव्याहारात् एवं निर्णयः क्रियते। एवम् अन्यत् उदाहरणमपि अस्ति। तर्हि मधुकरशब्दस्य भ्रमरः अर्थः। एवं प्रकृतेपि किं स्वीकर्तव्यम्? एतद् उदाहरणं खलु। प्रकृतविषये योजनीयं। राजा राजसूयेन स्वराज्यकामो यजेत इत्यत्र राजसूयपदस्य अर्थः कः इति निर्णेतव्यम्। अन्यत् सर्वं तद् अतिरिक्तं, राजसूयपदातिरिक्तं सर्वं प्रसिद्धम्। अप्रसिद्धं पदं राजसूयपदं, तस्य अर्थनिर्णयः कर्तव्यः। तर्हि एतावत्पर्यन्तं विषयः ज्ञातो वा? राजसूयपदं यदि आख्यातपरतन्त्रं भवति चेत् किं भवति इति पूर्वम् उक्तं ग्रन्थे खलु। तद् अग्रे वक्तव्यम्। आख्यातपरतन्त्रं चेत् किं भवति इति एतत् चित्रं दर्शयति। यजि धातुः आग्नेयादीन् सर्वान् प्रधानान् वदति, एवं प्रयाजांश्च वदति। अतः दर्शपूर्णमासशब्दस्य ये सर्वे यागाः अर्थः, परन्तु आख्यातपरतन्त्रं नास्ति, अतः सर्वे यागाः न अर्थः, अपि तु केवलं प्रधानयागाः ये षड् सन्ति ते एव दर्शपूर्णमासपदस्य अर्थः। तर्हि दर्शपूर्णमासशब्दस्य अर्थः कः? किमर्थम् एवम् अर्थः आगतः खलु। आग्नेयादि षड्यागाः एव स्वीकर्तव्याः। कुतः? बहवः यागाः सन्ति, सर्वेषां ग्रहणं कुतः न भवति? केवलं षण्णामेव यागानां ग्रहणं कुतः इत्युक्ते एतत् चित्रं दर्शयति। किम्? आग्नेयादि षड्यागाः सन्ति दर्शपूर्णमासयोः। दर्शपूर्णमासौ इति पदं खलु। दर्शः इति पदम् अनन्तरं पूर्णमासः इति पदं, द्वाभ्यां मिलित्वा दर्शपूर्णमासौ इति जातम्। दर्शे षड्यागाः सन्ति। दर्शः नाम अमावास्या, अमा। पूर्णिमा नाम तिथि। अनन्तरं तर्हि आग्नेयादि षड्यागाः सन्ति दर्शपूर्णमासयोः। दर्शे त्रयः यागाः, पूर्णिमायां त्रयः यागाः। दर्शे के यागाः? यदाग्नेयो अष्टाकपालो अमावास्यायां पौर्णमास्याञ्च च्युतो भवति इति पौर्णमासी पदमस्ति। एवम् अमावास्यायाम् इति पदमस्ति खलु। अमावास्याकाले एवं पूर्णिमाकाले अग्नेयागः कर्तव्यः इति वदति तद्वाक्यं। द्वितीयं वाक्यमस्ति ऐन्द्रं दधि अमावास्यायाम्। ऐन्द्रदधियागः कदा कर्तव्यः? अमावास्यायां कर्तव्यः, अमायां कर्तव्यः इति उक्तम्। अनन्तरम् ऐन्द्रं पयः अमावास्यायां, पयोयागोपि अमावास्यायां कर्तव्यः। पयः नाम क्षीरं, क्षीरद्रव्यकम्। अनन्तरम् एतत् ऐन्द्रं दध्यमावास्यायां नाम दधिद्रव्यकम्। अग्रे उपांशयाजः वीतः। तावब्रूता मग्निशोमावाज्यस्यो नामुपांशो पौर्णमास्यां यजन्। अतः पै इति जातं, पौ इति कर्तव्यं। पौर्णमास्यां यजन्। तर्हि पूर्णिमाकाले कर्तव्यम् इति ज्ञातम्। अग्रे किमस्ति? अग्निशोमीयपुरोडाशयागः।
तत्रापि किमस्ति तावब्रूताम् अग्निशोमावाज्यस्यैव नावपांशो पौर्णमास्यां यजन् अग्निशोम्य वाक्यस्य ताभ्यामेतम् अग्निशोम्य इति वाक्येन विहितम् तत्रापि किमस्ति पूर्णिमा पदमस्ति तर्हि त्रयः यागाः पूर्णिमायां त्रयः यागाः अमावास्यायां कर्तव्याः भवन्ति आग्नेययागः उभयत्र भवति किमर्थं पदद्वयमस्ति पौर्णमास्याम् अमावास्यायाम् इति पदद्वयमस्ति तर्हि कालसम्बन्धः इदानीं ज्ञातः तस्मिन् काले कः यागः इति तादृश अमादिपदवशात् ज्ञातः तस्मिन् काले कः यागः एवं पूर्णिमायां त्रयः यागाः एवम् अमावास्यायां त्रयः यागाः इति ज्ञातं खलु दर्शपूर्णमासपदञ्च कालनिमित्तं दर्शपूर्णमासाभ्याम् इति पदमस्ति खलु वस्तुतः दर्शपूर्णमासाभ्यां नाम कः अर्थः पूर्णिमायाम् एवं अमायाम् इत्येव अर्थः अमावास्या काले पूर्णिमा काले इत्येव अर्थः कालः एव अर्थः किमर्थं काले प्रसिद्धं पदं तथापि किं स्वीक्रियते यागाः इति स्वीक्रियते षड्यागाः किमर्थं तद्योगः च आग्नेयादिषु उत्पत्तिवाक्यैः अवगतः तद्योगः कालयोगः अमावास्या कालयोगः पूर्णिमा कालयोगः कालयोगः नाम सम्बन्धः कालसम्बन्धः आग्नेयादिषु उत्पत्तिवाक्यैः अवगतः उत्पत्तिवाक्यानि सन्ति पञ्च खलु पञ्चवाक्यैः किं ज्ञातम् एतत् सर्वम् उत्पत्तिवाक्यम् उत्पत्तिवाक्यस्य लक्षणं किम् उत्पत्तिवाक्यं बोधकं वाक्यम् उत्पत्तिवाक्यम् इति उक्तं वा अग्निहोत्रं जुहोति इत्यत्र कालस्वरूपम् उक्तं वा कालः उक्तो वा नास्ति कर्मणः स्वरूपं खलु कर्मस्वरूपमात्रबोधको विधिः अधिकारविधिः खलु मात्रपदेन कस्य व्यावृत्तिः एतद् अधिगतं खलु पूर्वं कर्मस्वरूपमात्रबोधको विधिः कर्मणः द्वे रूपे द्रव्यं देवता च तर्हि द्रव्यविषये देवताविषये एवं कर्मणः स्वरूपविषये यद्वाक्यं वदति मात्रम् इति पदमस्ति खलु कर्मस्वरूपमात्रबोधकः मात्रपदेन किं स्वीकर्तव्यं फलस्य व्यावृत्तिः फलविषये न वक्तव्यं केवलं कर्मणः रूपविषये वक्तव्यं कर्मणः आकारः कः इति वक्तव्यं तर्हि एतत् किम् आग्नेयादिकर्मणः स्वरूपं वदति अतः उत्पत्तिवाक्यम् उत्पत्तिवाक्यैः अवगतः कालसम्बन्धः अवगतः किमर्थं कालबोधकं पदम् अस्ति उत्पत्तिवाक्यम् अतः तद्वाचित्वेन दर्शपूर्णमासपदं प्रसिद्धम् तद्वाचित्वेन कालयोगः अस्ति आग्नेयादिषु अतः दर्शपूर्णमासपदमपि कालयुक्त आग्नेयादीन् षण् यागान् यागानां बोधकम् न च आग्नेयादीनां बहुत्वात् द्विवचनान्तत्वम् अस्य अनुपपन्नम् इति वाच्यम् कति यागाः सन्ति षड्यागाः सन्ति आग्नेयादयः तर्हि व्याकरणे सूत्रं किमस्ति बहुषु बहुवचनं खलु द्वेकयोर्द्विवचने एकवचने खलु द्विवचनं कदा भवति वस्तुद्वयमस्ति चेदेव खलु बहुषु बहुवचनं बहुवचनं कदा भवति बहुषु त्र्यधिकपदार्थाः यत्र भवति तत्रैव बहुवचनस्य प्रयोगः अत्र बहवः यागाः सन्ति षड्यागाः सन्ति तर्हि कस्य वचनस्य प्रयोगः कर्तव्यः बहुवचनस्य प्रयोगः कर्तव्यः किमिति दर्शपूर्णमा कर्तव्यम् दशपूर्णमासैः खलु परन्तु किं जातं किं कृतं द्विवचनं कृतं द्विवचनप्रयोगः कृतः दर्शपूर्णमासाभ्याम् इति खलु तर्हि अनुपपत्तिर्भवति खलु उपपत्तिः न भवति
समन्वयः कथं? दर्शपूर्णमासैः इति वक्तव्यं। दर्शपूर्णमासेभ्यः क्रियते वा दर्शपूर्णमासेभ्यः इति उक्तं? दर्शपूर्णमासार्थं यागो वा? नास्ति खलु? तत्र का विभक्तिः? चतुर्थी वा? तृतीया खलु? सोमेन यजेत वा अन्यत् किम्? न जुहोति चित्रया यजेत खलु? तृतीया अस्ति खलु? तत्र नाम कः यागः कर्तव्यः? तद्वत् अत्रापि तृतीया खलु? यतोहि उत्पत्तिविधौ धात्वर्थस्य कथमन्वयः? पूर्वमागतम् उत्पत्तिविधिः जातः समाप्तः। इदानीं द्वितीयविधिः चलति योगविधिः। सर्वदा उत्पत्तिविधौ धात्वर्थः किं भवति? करणं भवति, साधनं भवति। उत्पत्तिविधिर्वा तत्र धात्वर्थः सर्वदा साधनम्। अग्निहोत्रं जुहोति उत्पत्तिविधि। अग्निहोत्र होमेन इष्टं भावयेत्। होम से इष्ट पावो, फल पावो। अग्निहोत्र होमेन तृतीया। विनियोगविधिः भवति चेत् धात्वर्थस्य कथमन्वयः? साधनं जातं, करणं जातं, साधनत्वेन अन्वयः इति उक्तं। तर्हि अवशिष्टं किं? साध्यत्वेन, साध्यत्वेन अन्वयः। विनियोगविधौ धात्वर्थः साध्यं भवति, दद्ना जुहोति, दद्ना होमं भावयेत् इत्युक्ते होमं साध्यं द्वितीय। जुहोति इत्यत्र कः धातुः? हु धातुः। हु धात्वर्थः होम। यजि धात्वर्थः, यजि धात्वर्थः कः? याग। यजि धात्वर्थः याग, हु धात्वर्थः होम। तर्हि अत्र किमस्ति? उत्पत्तिविधि, उत्पत्तिविधिवत् खलु? अधिकारविधिः उत्पत्तिवदेव साधनत्वेन अन्वयः। किमर्थं? फलं साध्यं भवति। यथा उत्पत्तिविधौ अग्निहोत्र होमेन इष्टं भावयेत् इति सामान्याकारेण फलम् इष्टं भावयेत्। किं तदिष्टम्? अधिकारविधिः समर्पयति, स्वर्गं खलु? तर्हि उत्पत्तिविधिवदेव अधिकारविधौ अपि अन्वयः, होमेन भावयेत्। अग्नियादीनां बहुत्वात् द्विवचनान्तत्वम् अस्य अनुपपन्नम् इति वाच्यम् खलु? द्विवचनस्य अन्वयो न भवति, द्वित्वस्य अन्वयो न। विद्वद्वाक्यद्वय समाधानं दीयते। विद्वद्वाक्यद्वय सिद्ध समुदायद्वय अभिप्रायेण तदुपपत्तेः उपपद्यते, संभवति। किं संभवति? द्विवचनस्य अन्वयः संभवति। किमर्थम्? अग्रे गम्यताम्। विद्वद्वाक्यद्वयम् अस्ति। विद्वद्वाक्यं नाम अयं पुरुषः विद्वान् इति उच्यते खलु? तर्हि एतद् ज्ञानवत् वाक्यं वा? अस्य वाक्यस्य ज्ञानमस्ति, स्वयं ज्ञानमस्ति। विद्वत् पदघटितं वाक्यं, विद्वत् पदघटितं वाक्यं विद्वद्वाक्यं। विद्वान् इति पदमस्ति खलु, अतः अस्य वाक्यस्य नाम विद्वद्वाक्यम्। कति वाक्यानि सन्ति? कति वाक्यानि विद्वद्वाक्यानि? साक्षात् अस्ति खलु, वाक्यद्वयमस्ति। द्वे वाक्ये स्तः खलु। य एवं विद्वान् अमावास्यां यजते, य एवं विद्वान् पौर्णमासीं यजते इति विद्वद्वाक्यम्। एतत् किं करोति? अमावास्या नाम दर्शः। अमावास्या काले ये यागाः सन्ति तान् गृह्णाति, समूहं करोति। एतत् किं करोति? पूर्णिमायां ये यागाः सन्ति तान् सङ्कलयति खलु। तर्हि किम् अस्ति? इदानीं ग्रूप् द्वयं जातं, समूहद्वयं जातं। पूर्णिमायाम् एकः समूहः, अमावास्यायां
एकः समूहः। किमर्थं समूहः? अत्रापि अमावास्यापदं कालं वदति, पूर्णिमापदं कालं वदति। कालयोगः केषु अस्ति? आग्नेयादिषु अस्ति। एवं कालयोगात् समूहद्वयं भवति। यथा अस्माभिः आह्वानं यदा कदाचित् यदा कर्तव्यं तदा किं क्रियते? शास्त्रीछात्राः आगच्छन्तु, ये गणेश सुरेश इत्यादिकं बहु समयः भवति। तस्मिन् समये किम् उच्यते? शास्त्रीछात्राः आयान्तु, आचार्यछात्राः गच्छन्तु। आचार्यशब्दः किं करोति? आचार्यछात्राः इति शब्दः समूहं करोति, समूहं सम्पादयति, प्रूफ् करोति। एवमेव एतदपि समूहं सम्पादयति। आग्नेयादीनाम् एकः समूहः, पूर्णिमायाः एकः समूहः, पौर्णमास्याः एकः समूहः इति समूहद्वयम्। समूहद्वयस्य मेलनं केन क्रियते? दर्शपूर्णमासाभ्याम् इति पदे। एतद्वाक्यं समूहं सम्पादयति। वाक्यद्वयमस्ति तर्हि समूहद्वयं जातं। समूहद्वयस्य मेलनं केन क्रियते? दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यनेन। त्रयाणां यागानां समूहः एकत्र जातः, एवम् अन्यत्र त्रयाणां समूहः जातः, समूहद्वयं जातम् इदानीं। द्वयं चेत् का विभक्तिः? द्विवचनं खलु। तर्हि दर्शपूर्णमासाभ्याम् इति द्विवचनस्य उपपत्तिर् अन्वयो। किमर्थं? समूहद्वयमेव अस्ति, समूहत्रयं नास्ति। तर्हि दर्शपूर्णमासाभ्याम् इति पदं साक्षात् यागं न वदति, समूहं वदति खलु। अतः उपपद्यते विद्वद्वाक्यद्वयसिद्ध समुदायद्वय अभिप्रायेण तदुपपत्ते। तदुपपत्तेः नाम तत्सम्भवति। तत् नाम किम्? द्विवचनस्य उपपत्तिः। एवञ्च दर्शपूर्णमासपदस्य आग्नेयादिवाचित्वे निर्णीते यजेत इति आख्यातमपि तानेव वदति। आख्यातपरतन्त्रं नास्ति इत्यत्र उदाहरणं दृश्यमानमस्ति। दर्शपूर्णमासपदस्य आग्नेयादिवाचित्वे, आग्नेयादि षड्यागबोधकत्वं दर्शपूर्णमासपदस्य ज्ञातम्। निर्णीते, निर्णयो जातः। अतः यजेत इति आख्यातम् अपि तानेव वदति। नेक्स्ट गम्यते। नेक्स्ट पूर्वं इदानीं किम् अस्ति? अधोभागे दृश्यताम्। दर्शपूर्णमासपदस्य निर्णयो जातः खलु। दर्शपूर्णमासपदस्य अर्थः कः इति। अतः यजेत पदं किं करोति? दर्शपूर्णमासपदम् अनुसरति। दर्शपूर्णमासपदं यम् अर्थं वदति तमर्थं यजेत पदं वदति। किमर्थं? दर्शपूर्णमासपदस्य अर्थः निर्णीतः, तदनुसारेण यजेत इति पदस्य निर्णयः क्रियते। पूर्वं तु तथा नासीत्। यजेत पदं यम् अर्थं वदति तमर्थं राजसूयपदं वदति। एवञ्च दर्शपूर्णमासपदम् आग्नेयादिवाचित्वे निर्णीते यजेत इति आख्यातम् अपि तानेव वदति। तान् नाम आग्नेयादीन् वदति खलु। न हि तदुक्तौ स्वार्थत्यागः भवति। स्वार्थस्य त्यागः भवति वा? इदानीम् आग्नेयादि षड्यागाः उक्ताः, स्वार्थस्य त्यागः भवति वा इत्युक्ते स्वार्थस्य त्यागो न, स एव अर्थः। पूर्णमासपदस्य आग्नेयादि एव षड्यागाः एव अर्थः। राजसूयपदं तु अनिर्णीतार्थम्, अनिर्णीतार्थकम्। राजसूयपदस्य अर्थः कः इति निर्णयो न जातः। अतः न आख्यात, अतः तत् आख्यातपरतन्त्रमेव। आख्यातः नाम धातुः, धातुः यमर्थं वदति तमेव अर्थं राजसूयपदं वदति। तच्च अविशेष, वारं बहुधा उच्यते एव खलु। दृढार्थं पदस्य अर्थनिर्जातः अप्रसिद्धं पदं, ज्ञापनार्थं वारं वारं बहुधा उक्तं, तदेव पदम्।
तच्च अविशेषात् सर्वेषु इष्टिपशु सोमेषु विद्यते। इष्टिपशु सोमेषु राजसूयपदस्य सारः। तत्परतन्त्रत्वात् राजसूयपदमपि तानेव वदति। आख्यातपदं किं करोति? सोमयागादीन् वदति खलु, यागादीन् सर्वान् वदति। एवमेव यजेतपदं कम् अर्थं यम् अर्थं वदति तमेव अर्थं राजसूयपदमपि वदति। तदेव उक्तं तत्परतन्त्रत्वात् आख्यातपरतन्त्रत्वात् राजसूयपदम् अपि तानेव वदति, सोमयागादीन् वदति। अनन्तरं न च राजसूयशब्दस्य राजा सूयते यत्र इति व्युत्पत्त्या सोमाभिषव निमित्तत्वात् तस्य च सोमम् अभिशुणोति इति वाक्येन सोमयागे अवगतत्वात् तद्वाचित्वमेव न इष्टिपशु वाचित्वम् इति वाच्यम्। अग्रे गम्यताम्। अग्रे इदानीं राजसूयशब्दः अस्ति। राजसूयः, राजसूयशब्दस्य अर्थः कः इत्युक्ते राजा सूयते यत्र इति राजसूयः। यत्र नाम यस्मिन्, यस्मिन् यागे राजा, राजा नाम यः क्षत्रियो भवति, यः लोके राजा इति उच्यते, चक्रवर्ती राजा, तस्य निष्पीडनं क्रियते वा? समानीय अभिशपो नाम निष्पीडनं। राजा नाम सोमः, राजा नाम अत्र सोमः, सोमलता। राजा सोमः सूयते अभिशूयते, अभिशवः कृत्वा रसनिष्पीडनं क्रियते। कथं किं क्रियते? क्षालनं कृत्वा किं क्रियते? पीडनं क्रियते खलु, चोडना। राजा सोमः सूयते अभिशूयते यत्र यस्मिन् यागे, सः यागः भवति राजसूयः। तर्हि सोमाभिशवः एव प्रवृत्तिनिमित्तं। राजसूयपदस्य प्रवृत्तिनिमित्तं किम्? सोमाभिशवः। सोमाभिशवः कुत्र भवति? केवलं सोमयागे भवति खलु। तद् अतिरिक्तयागे इष्टिषु पशुयागेषु द्रव्यं सोमः नास्ति। सोमः नास्ति चेत् अभिशवो अपि न। यत्र सोमलता भवति, लता विशेषः भवति, तत्रैव निष्पीडनं। इत्यादीनां निष्पीडनेन सारप्राप्तिर्भवति वा? नास्ति। तत्र आवाहनम् इत्यादिकं कर्तव्यं खलु, कुट्टनं कर्तव्यं, पेषणं कर्तव्यं। यत् अभिशवस्य प्रयोगो अपेक्षा नास्ति। तर्हि सोमयागे एव अभिशवः भवति। तर्हि राजसूयः नाम केवलं सोमयागः, न तु इष्टिः न तु पशुः खलु। केवलं सोमयागस्य नाम राजसूयः इति भवति। किमर्थम्? इष्टिः अपि स्वीक्रियते, पशुयागः अपि स्वीक्रियते, एवं सोमयागोपि स्वीक्रियते इति कथं न भवति खलु इति प्रश्नः। न च राजसूयशब्दस्य राजा सूयते, राजा सोमः सूयते अभिशूयते यत्र इति व्युत्पत्त्या सोमाभिशवनिमित्तत्वात्, सोमाभिशवनिमित्तं प्रवृत्तिनिमित्तं सोमाभिशवः यत्र वर्तते तत्रैव राजसूयपदस्य। तस्य च सोमम् अभिशुनोति इति वाक्येन सोमयागे अवगतत्वात्, सोमयागे ज्ञातं, सोमयागे अभिशवो। अतः सोमयागस्य नाम केवलं सोमयागस्य नाम राजसूयः। अवगतत्वात् तद्वाचित्वमेव, तद्वाचित्वं नाम शब्देन किं स्वीकर्तव्यं? सोमयागवाचित्वं। केवलं सोमयागं वदति राजसूयपदं, न इष्टिपशुवाचित्वं। नाम दर्शपूर्णमासयोः याः विकृतयः सन्ति ताः। पशुवाचित्वं, पशुर्नाम पशुयागः। पशु नाम केवलं पशुः इति नास्ति, चतुष्पात् भवति खलु, प्राणिविशेषो नास्ति। पशुः नाम पशुयागः, पशुद्रव्यकः इति तन्नास्ति। सा सम्यक् उक्तवती।
किम् अग्निशोमीय पशुयागस्य विकृतयः या सन्ति ताः स्वीकर्तव्याः। यागाः यागाः पशुवाचित्वम् इति वाच्यम् एतत् सर्वं न वक्तव्यं। यागाः अपि राजसूयाः भवति इति वक्तव्यम्। न हि अभिषेचनीयादि सोमयागेषु अभिशवः प्रत्यक्षेण वाक्येन चोदितः अस्ति तद्वाक्यस्य ज्योतिष्ठोमे सत्वा। अत्र समाधानं दीयते। न च आरभ्य वाच्यं पर्यन्तं प्रश्नः खलु सर्वदा एवमेव आरम्भात् एवमेव जातं। न च आरभ्य वाच्यपर्यन्तं प्रश्नः क्रियते अनन्तरं समाधानं। किं समाधानं? न हि अभिषेचनीयादि सोमयागेषु सोमयागः अभिषेचनीयः खलु अभिषेचने इति नाम कीदृशयागः इत्युक्ते इष्टिर्भवति वा पशुयागः भवति वा इत्युक्ते न भवति अतः सोमयागो भवति। अभिशवः प्रत्यक्षेण वाक्येन चोदितः प्रत्यक्षवाक्यं तत्र न विहितं सोमम् अभिशृणोति इति तादृशं वाक्यं प्रकृतौ अस्ति विकृतौ नास्ति। तर्हि प्रकृतौ प्रत्यक्षं ज्योतिष्ठो मे प्रत्यक्षं वाक्यं प्रत्यक्षतया पठितम् अत्र तु नास्ति न पठितं वाक्येन चोदितः नाम विहितः अस्ति तद्वाक्यस्य ज्योतिष्ठो मे सत्वा। सोमम् अभिशृणोति इति वाक्यं कुत्र अस्ति? ज्योतिष्ठो मे। ज्योतिष्ठो मे नाम सोमयागे सोमयागे अस्ति। अतिदेशात् तत्सम्बन्धः अवगतः इति चेत् पुनः प्रश्नः क्रियते। अतिदेशात् भवति खलु खलु ज्योतिष्ठोमात् अभिषेचनीयं प्रति अतिदेशो भवति। इष्टिषु अतिदेशो न भवति पशुयागेषु अतिदेशो न भवति। केवलं कुत्र अतिदेशः? केवलं सोमयागे अभिषेचनीये अतिदेशः। तर्हि सोमाभिशवः आगतः अतिदेशद्वारा किं वक्तुं शक्यते? राजसूयपदस्य प्रयोगः कर्तुं शक्यः इति प्रश्नः। तत्र उच्यते अतिदेशात् तत्सम्बन्धः अवगतः इति चेत् नास्ति शक्यते। अतिदेशस्य फलसम्बन्धोत्तरकालिकत्वेन राजसूयेन स्वराज्यकामो यजेत इति एतद् वाक्यार्थ अवगति उत्तरकालिकत्वात् इति समाधानं। किम्? अतिदेशस्य फलसम्बन्धोत्तरकालिकत्वेन देशः कदा भवति? फलसम्बन्धोत्तरं भवति। अतिदेशकल्पना कदा क्रियते? पूर्वम् उत्पत्तिवाक्यस्य दर्शनं क्रियते अधिकारवाक्यस्य वा उत्पत्तिवाक्यस्य वा खलु तद्दृष्ट्वा किं निर्णीयते? एतत् फलमस्ति। उत्पत्तिवाक्यं स्वीकुर्मश्चेत् इष्टं भावे किमपि इष्टं किमपि फलं लभ्यते तर्हि फलावगमनं भवति आदौ खलु वाक्यदर्शनेन उत्पत्तिवाक्यस्य वा अधिकारवाक्यस्य वा दर्शनेन फलसम्बन्धः ज्ञायते। फलं किं? तो हि भावनायाम् आकाङ्क्षात्रयं किम्? आदौ इति कर्तव्यताकाङ्क्षा अनन्तरं साधनाकाङ्क्षा अनन्तरं फलाकाङ्क्षा इति वा? पूर्वं साध्याकाङ्क्षा अनन्तरं साधनाकाङ्क्षा अनन्तरं इति कर्तव्यताकाङ्क्षा खलु। तर्हि इति कर्तव्यताकाङ्क्षा कदा भवति? साधनाकाङ्क्षा समनन्तरम् आदौ न भवति। पूर्वं साध्यं किं? लोकेपि अस्ति एतद् डिप्लोमा अस्ति डिप्लोमा करोतु इति वदामश्चेत् किं कुर्मः? मया किमर्थं कर्तव्यं? मम फलं किम्? एतद् वर्क्शाप् चलति आगम्यताम् इति यदा शृणुमः तदा किं भवति मनसि? आदौ साध्याकाङ्क्षा भवति खलु। मह्यं कः उपकरोति इति आकाङ्क्षा न भवति। मया कथं प्रवेशः कर्तव्यः इत्यादि आकाङ्क्षा न भवति। मम फलं किं? मम साध्यं किं? मया एतत् कर्म क्रियते चेत् मम साध्यं किम्? लोके एतद् आदौ साध्याकाङ्क्षा अनन्तरं किं? साधनाकाङ्क्षा। तावत्पर्यन्तं गत्वा आगम्यताम् इति वदामश्चेत् गमनेन किं फलम् इति आदौ आकाङ्क्षा। अनन्तरं किं? गन्तुं साधनं किम् इति अनन्तरमेव साधनं किम्? साधनं किम्? ईषत् विशिष्टं नूतनमस्ति तदा मया कथं गन्तव्यम् इति प्रश्नः। अनन्तरमेव कथं? पूर्वं साध्यं साधनम् अनन्तरं कथम् इति कर्तव्यता। तर्हि किं? फलसम्बन्धोत्तरं
अतिदेशस्य कल्पना कदा क्रियते? फलस्य अतिदेशो नास्ति, एकं जातं। साधनस्यापि अतिदेशः। किमर्थं? साधनम् इत्युक्ते प्रधानमेव। प्रधानं विकृतौ विहितमेव भवति। फलमपि विहितं। शौर्यं चरुं निर्वपेत् ब्रह्मवर्चसकामः। शौर्यं चरुं निर्वपेत्। निर्वपेत् नाम यागः कर्तव्यः। यागः प्राप्तः। यागः कः? साधनं खलु। ब्रह्मवर्चसकामः। ब्रह्मवर्चस फलमपि अवगतं, साधनमपि अवगतं खलु। एवम् आकाङ्क्षापि एवं क्रमेण भवति, एकस्मिन् क्षणे न भवति। एकस्मिन् क्षणे भवति वा इति कृत्वा आकाङ्क्षा पूर्वमपि आगतं किमस्ति? फलविशेषाकाङ्क्षा कलुषितत्वेन सोमेन यजेत इत्यत्र वाक्यार्थनिर्णयसमये किमागतं? फलविशेषाकाङ्क्षा कलुषित इति आगतं वा? इति कर्तव्यतायाः विस्पष्टम् अनुत्थान, स्पष्टतया उत्थानं नास्ति इति कर्तव्यताकाङ्क्षा न उत्थिता भवति आदौ। किमर्थं? फलाकाङ्क्षा अस्ति। एक अन्यस्मिन् विषये अस्माकम् आकाङ्क्षा अस्ति खलु। अतः इति कर्तव्यता का इति स्पष्टतया उत्थानं नास्ति। स्पष्टतया उत्थानं कदा भवति इत्युक्ते यदा फलं ज्ञायते तदा खलु। तद्वदेव वदति। तर्हि इति अतिदेशस्य कल्पना कदा क्रियते इत्युक्ते फलसम्बन्धे सति, अनन्तरं साधनसम्बन्धे सति, अनन्तरमेव क्रियते इति कर्तव्यता। तृतीयाकाङ्क्षा भवति इति कर्तव्यता, तदानीं पार्श्वे किमस्ति इति कर्तव्यता। अङ्गं न पठितमस्ति, विकृतौ फलं पठितं, फलं निर्दिष्टम्, अनन्तरं यागज्ञानमपि आगतं विकृतावेव, परन्तु अङ्गं नास्ति। अङ्गं नास्ति इत्यतः तर्हि अङ्गं कस्मात् प्राप्तव्यम् आकाङ्क्षा अनन्तरं भवति। अतिदेशस्य अतः तदा अतिदेशो क्रियते। सम्बन्धः अनन्तरं साधनेन साकं सम्बन्धः अनन्तरमेव इति कर्तव्यताकाङ्क्षा भवति अतिदेशस्य। अतिदेशस्य फलसम्बन्धोत्तरकालिकत्वेन फलसम्बन्धोत्तरकालमेव फलसम्बन्धानन्तरमेव अतिदेशः कल्प्यते। राजसूयेन स्वराज्यकामो यजेत इति एतद्वाक्यार्थ अवगत्युत्तरकालिकत्वात्, वाक्यार्थस्य अवगमनानन्तरं स्वराज्यकामो यजेत इति पदस्य अर्थः कः इति दृष्टम्। अनन्तरं राजसूयपदस्य अर्थः कः इति चिन्तनीयम्। अनन्तरमेव इति कर्तव्यता का इति चिन्तनीयम्। शौर्यं चरुं निर्वपेत् ब्रह्मवर्चसकामः। सूर्यपदस्य कः अर्थः? शौर्यम् इति पदस्य कः अर्थः? चरुपदस्य कः अर्थः? एवं सर्वं विचिन्त्य अनन्तरमेव इति कर्तव्यता का इति विचारः। एतद्वाक्यार्थ अवगत्युत्तरकालिकत्वात् इति समाधानं दत्तं। ये आदौ स्वस्य ज्ञानं प्राप्तव्यं, साधनज्ञानं प्राप्तव्यम्। आदौ साधनज्ञानं प्राप्तव्यम्, अनन्तरं पूर्वं फलज्ञानमपि प्राप्तव्यम्, अनन्तरमेव अङ्गविषये आकाङ्क्षा। तेन हि वाक्येन फलसम्बन्धे बोधिते पश्चात् कथं भावाकाङ्क्षायाम् अतिदेशकल्पना उक्तं खलु। फलसम्बन्धः अनन्तरमेव अङ्गविषये चिन्ता। लोके कन्नडभाषायाम् एकम् आभाणकमस्ति, भाषायां न ज्ञायते। पूर्वम् उदरपूरणम्, अनन्तरमेव जटायाः उपरि मल्लिका स्थापनीया इति मल्लिका विषये अनन्तरं भाषायां पूर्वं चिन्ता कुत्र भवति? उदरपूरणं किम्? उदरपूरणं कथं? सत्यम्। अनन्तरमेव अन्यस्य विषये चिन्ता। नाम आभूषणादिविषये चिन्ता कदा भवति? उदरपूर्त्यनन्तरम्। आदौ मम अलङ्कारपदार्थाः के सन्ति आदौ विचारो नास्ति खलु। पूर्वं मम उदरस्य पूरणं केन भवति इति आदौ, अनन्तरमेव अलङ्कारविषये। तद्वदेव अत्रापि फलविषये आदौ आकाङ्क्षा, अनन्तरमेव इतरांशे आकाङ्क्षा। अतः ततः प्रागेव एतद्वाक्यार्थो वर्णनीयः। तैः किमुक्तम्? अतिदेशो भवति। अतिदेशानन्तरं सोमयागः इति वक्तुं शक्यते, सोमयागः इव राजसूयः इति वक्तुं शक्यते। एवं नास्ति। आदौ
फलं किम् इति अनन्तरं यागस्वरूपं चिन्तनीयं खलु। अनन्तरमेव इति कर्तव्यम् इति देशो भवति। इदानीं तर्हि राजसूयपदस्य अर्थः न निर्णीतः, तर्हि अतिदेशो न भवति। अतिदेशस्य प्राप्त्यभावे सोमाभिषवनिमित्तेन सोमयागे राजसूयपदस्य प्रयोगः कर्तुं खलु। ततः प्रागेव एतद्वाक्यार्थो वर्णनीयः। तदा च अभिषवस्य अनवगतत्वात् राजसूयपदम् अप्रसिद्धार्थम्। पूर्वं किं फलविषये आकाङ्क्षा, अनन्तरं साधनविषये, नाम राजसूययागविषये। राजसूयः कः? राजसूयपदस्य अर्थनिर्णयकाले अतिदेशो नागतः, अभिषवज्ञानमपि नास्ति, अभिषवस्य अनवगतत्वात् अभिषवस्य प्राप्तिर्नास्ति, तर्हि सोमयागे प्रयोगो न भवति। अतः राजसूयपदम् अप्रसिद्धार्थकं खलु। ततः एव राजसूयपदम् अव्युत्पन्नं। तर्हि राजसूयपदं किम्? अव्युत्पन्नपदम्। उदाहरणं दीयते किम्? अश्वकर्णशब्दवत् इत्युक्तं साम्प्रदायिकैः। साम्प्रदायिकाः एवं राजसूयपदं के अश्वकर्णशब्दवत् अस्ति। अश्वकर्णो नाम अश्वस्य कर्णः अश्वकर्णः इति व्युत्पत्तिर्नास्ति, अपि तु किं राजसूय नाम एतादृशवृक्षविशेषः, कुशिकः अथवा शालवृक्षः इति नाम अश्वकर्णशब्दस्य वृक्षविशेषे रूढः, यौगिकं पदं नास्ति। एवं राजसूयपदमपि पदं यौगिकं पदं नास्ति। किमस्ति? अव्युत्पन्नं। यथा अश्वकर्णपदम् अस्ति तदेव राजसूयपदमपि अनिर्णीतार्थकम् अवगतं वा? अग्रे एवञ्च अप्रसिद्धार्थत्वेन परतन्त्रत्वात् राजसूयपदेन इष्टिपशु सोमयागाः। तर्हि इदानीं मध्ये प्रश्नः कृतः आसीत्, केवलं सोमयागस्य नाम राजसूयः इति भवति, तन्न भवति इति। तर्हि पूर्ववदेव जातं किं? राजसूयो नाम सोमयागोऽपि भवति, इष्टिः इति यागाः पशु। एवञ्च नाम एवञ्च इति पदस्य प्रयोगः कदा क्रियते? तथा च, एवञ्च इत्यादिकं यदा कन्क्लूजन् कर्तव्यं तदा एवं दीयते, निष्कर्षः यदा दीयते। एवञ्च अप्रसिद्धार्थत्वेन आख्यातपरतन्त्रत्वात् राजसूयपदेन इष्टिपशु सोमयागाः उच्यते। तर्हि राजसूयो नाम कः? तयः पशवः नाम यागाः, ते च तैः प्राकृतैः धर्मैः निराकाङ्क्षा। अग्रे गम्यताम्। एतद् ह्यः अवगतं किं? सर्वेषां होमानां प्रकृतिः अग्निहोत्रम्, अनन्तरं सोमयागानां प्रकृतिः अग्निष्टोमः। अग्निष्टोमो नाम सोमयागस्य 7 संस्थाः सन्ति। अग्निष्टोमः, अत्यग्निष्टोमः, उक्त्याः, षोडशी, आप्तोर्यामः, वाजपेयः, अतिरात्रम् इति 7 संस्थाः सन्ति। 7 संस्थासु अग्निष्टोमः अन्यतमः। अग्निष्टोमः, अग्नेयः नास्ति। अग्निष्टोमः सर्वेषां सोमयागानां प्रकृतिः। किमर्थं प्रकृतिः? प्रकृतेः लक्षणम् उक्तं। समग्राङ्गो, यत्र समग्राङ्गोपदेशः सा प्रकृतिः। समग्रः नाम शतम् अङ्गानि अपेक्षन्ते चेत् सर्वाण्यपि सन्ति, अपेक्षितानि सर्वाणि अङ्गानि सन्ति, अतः प्रकृतिः इति व्यवहारः। तर्हि अग्निष्टोमे सर्वाण्यपि अङ्गानि सन्ति, सर्वे पदार्थाः सन्ति, अतः प्रकृतिः। एवं सर्वासाम् इष्टीनां प्रकृतिः दर्शपूर्णमासौ। अनन्तरं पशुयागा, सर्वेषां पशुयागानां प्रकृतिः अग्निशोमीया। अग्निशोमीय इत्युक्ते कदाचित् पुरोडाशयागोपि भवति। अग्निशोमीयाशः पूर्णमासयोः
अग्निशोमीय पुरोडाशः अस्ति खलु, सः यागः न स्वीकर्तव्यः, अग्निशोमीय पशुयागः स्वीकर्तव्यः। कदाचित् भ्रमो भवति, दशपूर्णमासीय अग्निशोमीय यागः पशुयागस्य प्रकृति, अग्निशोमीय पशुयागः, सोमे कति पशुयागाः सन्ति? सोमयागे पशुयागाः सन्ति, यः अन्यथा उक्तमासीत्, किं किम्? अग्निशोमीयः, सवनीयः, आनुबन्ध्याः इति त्रयः पशुयागाः। तत्र यः अग्निशोमीयः इति नाम दृष्टं, सः अग्निशोमीयागः एव प्रकृतिः। तर्हि पशुयागानां प्रकृतिः अग्निशोमीयः। राजसूये के सन्ति यागाः? इमे सन्ति खलु, विकृतिभूताः इमे यागाः सन्ति, राजसूये यागाः सन्ति, त्रयः सन्ति खलु, सर्वे सन्ति। तर्हि तेषां यदा आकाङ्क्षा भवति, सोमयागस्य यदा आकाङ्क्षा भवति इति कर्तव्यताकाङ्क्षा, अथवा इष्टीनां यदा आकाङ्क्षा भवति, पशुयागानां यदा आकाङ्क्षा भवति, तदा किं भवति? प्रकृतितः अङ्गानाम् अतिदेशो भवति खलु। तदेव उक्तं किं, ते च तैः प्राकृतैः, तैः नाम प्राकृतैः, प्रकृतितः, धर्मैः, धर्मः नाम अहिंसा परमो धर्मः इत्यादिकम् उक्तं खलु, अंगम, धर्मः नाम अंगम, धर्मैः अंगैः निराकाङ्क्षाः, ततः अंगानि आगतानि, ततः आकाङ्क्षा शान्ता, निराकाङ्क्षाः इति न प्रकरणं विदेवनादीनां राजसूये विनियोजकम्, प्रकरणं नास्ति, किमर्थं? प्रधानस्य आकाङ्क्षा शान्ता, राजसूयः इति अतिरिक्तो नास्ति। यथा आग्नेयादीनाम् अपेक्षया अतिरिक्तः दर्शपूर्णमासे यागः नास्ति खलु, आग्नेयादीनां षण्णां यागानां नाम भवति दर्शपूर्णमासे यागः इति। तद्वदेव राजसूयः इति यागानां यागसमूहस्य नाम तावत्, आग्नेयादिसमूहस्य नाम दर्शपूर्णमासौ इति। एवमेव एतेषां यागानां समूहः भवति, यागहोमादीनां समूहः भवति राजसूयः। राजसूयः इति अतिरिक्तो नास्ति। तैः प्राकृतैः धर्मैः निराकाङ्क्षाः इति न प्रकरणं विदेवनादीनां, देवनादिषु प्रकरणं विनियोजकं न। किमर्थम्? एतेषाम् आकाङ्क्षा शान्ता, विदेवनादिकं किम्? अपूर्वम् अङ्गं, नूतनम् अङ्गं। तर्हि राजसूयस्य आकाङ्क्षा नास्ति खलु, अतः प्रकरणं विनियोजकं नास्ति, प्रकरणं न भवति खलु। वस्तुतः किम् उदाहरणं दत्तम् अत्र? स्थानापेक्षया प्रकरणं प्रबलम् इत्यत्र उदाहरणं किं दत्तं? किम् उदाहरणं दत्तं? स्थानापेक्षया प्रकरणं प्रबलम्, राजा राजसूयेन स्वराज्यकामो यजेत इत्येव दत्तं। तत्र विदेवनादिकं राजसूययागं प्रति, विदेवनादिकं राजसूययागं प्रति अङ्गं, तेन प्रमाणेन स्थानापेक्षया प्रकरणं बलीयः इत्युक्ते कः अर्थः? प्रकरणप्रमाणेन विनियोगः, स्थानप्रमाणेन विनियोगः नास्ति इत्यर्थः। तर्हि प्रकरणस्य उदाहरणं जातं खलु, ग्रन्थे प्रकरणस्य उदाहरणम् इति दत्तं, परन्तु राजसूययागः नाम इमे यागाः, एतेषाम् आकाङ्क्षा शान्ता, प्रधानस्य आकाङ्क्षा शान्ता, केवलम् अङ्गानामेव विदेवनादीनाम् आकाङ्क्षा अस्ति। एकत्र आकाङ्क्षा अस्ति इत्युक्ते उभयाकाङ्क्षा नास्ति, तर्हि स्थानं जातं, स्थानप्रमाणस्य उदाहरणमेव जातम्। इदानीं किं विपरीततया गतं? स्थानापेक्षया प्रकरणं प्रबलम् इति उक्त्वा एतद् उदाहरणं दत्तं, परन्तु प्रकरणेन विनियोगो न। विनियोगो नाम अङ्गाङ्गीभावसम्बन्धः, अङ्गाङ्गीभावज्ञानम् अस्माभिः प्राप्तव्यमासीत्, किमङ्गं किम् अङ्गी इति, तत् प्रकरणेन भवति इति उक्तं, परन्तु विपरीततया इदानीं स्थानप्रमाणेन भवति इति जातं। स्थानप्रमाणस्य दौर्बल्यं प्रकरणप्रमाणस्य प्राबल्यम् इत्यत्र उदाहरणं दत्तं खलु, तन्न भवति इति इदानीम् उच्यते खलु। नाम सिद्धान्तो नास्ति अयं। निराकाङ्क्षाः इति न प्रकरणं विदेवनादीनां राजसूये विनियोजकम्,
उभयाकांक्षायाः अभावात्। उभयाकांक्षा नास्ति। प्रकरणं नाम किम्? उभयाकांक्षा। स्थानं नाम किम्? एकत्राकांक्षा। उभयत्राकांक्षा नास्ति खलु। न च प्रातिस्विकरूपैः नैराकाङ्क्षेऽपि न राजसूयत्वेन रूपेण नैराकाङ्क्षम् इति वाच्यम्। तर्हि अनेन वाक्येन किम् उच्यते? समाधानं दीयते वा? न च आरभ्य वाच्यं पर्यन्तं किं पृष्टं? समाधानं वा? किं प्रश्नः? न च आरभ्य वाच्यं पर्यन्तं प्रश्नः भवति। न च वाच्यं, न च वाच्यम्, एवं न वक्तव्यं, तावत्पर्यन्तं प्रश्नः। प्रातिस्विकरूपैः नैराकाङ्क्षेऽपि, प्रातिस्विकरूपेण पार्थक्येन, पार्थक्येन किं जातं? सोमयागादीनाम् आकाङ्क्षा शान्ता खलु। सोमयागस्य कृते अग्निष्ठोमात् अङ्गम् अतिदिष्टं, दर्श इष्टीनां कृते दर्शपूर्णमासयोः अङ्गम् अतिदिष्टं, पशुयागस्य कृते अग्निशो। तर्हि पार्थक्येन पृथक्तया प्रातिस्विकरूपेण आकाङ्क्षा शान्ता। परन्तु एतत् सर्वं मिलित्वा किं भवति? दर्शपूर्णमासयागः भवति, राजसूययागः भवति। तर्हि राजसूयस्य आकाङ्क्षा न शान्ता खलु इत्युक्ते तदपि नास्ति। किमर्थं? राजसूयः इति पृथक् नास्ति। एतेषाम् अपेक्षया यदि राजसूययागः पृथक् भवति तर्हि अन्या आकाङ्क्षा अस्ति इति वक्तुं शक्यते। परन्तु एतेषाम् अपेक्षया इले विकृतौ निर्दिष्टं खलु कृतिसमूहे, एतेषाम् अपेक्षया अतिरिक्तः राजसूययागो नास्ति, अयमेव यागः भवति। तदेव उक्तं प्रातिस्विकरूपैः नैराकाङ्क्षेऽपि, पार्थक्येन आकाङ्क्षा शान्ता चेदपि राजसूयत्वेन रूपेण नैराकाङ्क्षम् इति न वाच्यम्। राजसूयत्वेन आकाङ्क्षा, प्रातिस्विकरूपेण आकाङ्क्षा, प्रातिस्विकरूपेण नाम तीनाम् आकाङ्क्षा, सोमयागानाम् आकाङ्क्षा, पशुयागानाम् आकाङ्क्षा, पार्थक्येन आकाङ्क्षाद्वये प्रमाणाभावः। आकाङ्क्षाद्वयमस्ति इति नास्ति। केवलम् एकः यागः इत्युक्ते केवलम् एकवारम् आकाङ्क्षा खलु। आकाङ्क्षाद्वयं नाम द्विवारं साध्याकाङ्क्षा, द्विवारं साधनाकाङ्क्षा, द्विवारम् इति कर्तव्यताकाङ्क्षा इति द्विवारं नास्ति, एकवारमेव आकाङ्क्षा। आकाङ्क्षा त्रयं भवति परन्तु एकवारमेव भवति। राजसूयत्वेन एकवारम् आकाङ्क्षा, अनन्तरम् एवं तत्तद् यागत्वेन एकवारम् आकाङ्क्षा इति नास्ति। कदाचित् वयं जनानां समूहे पार्टी खलु, किमपि पार्टी यच्छतु, स्वीट् इत्यादिकं सा वदति एकवारं दत्तं खलु, तदा अस्माभिः किं क्रियते? एतत् तस्य कृते जातम्, एतत् निमित्तं जातम्, एतत् निमित्तेनापि दीयताम्। कदाचित् एवं पृच्छामि, द्विवारं प्राप्तम्, एवमेव द्विवारम् आकाङ्क्षा अस्ति वा इत्युक्ते द्विवारम् आकाङ्क्षा नास्ति, एकवारमेव आकाङ्क्षा। राजसूयत्वेनापि आकाङ्क्षा, एवम् इष्टित्वेन आकाङ्क्षा इति नास्ति, पृथक् पृथक् आकाङ्क्षा, एकवारम् आकाङ्क्षा। किमर्थं? राजसूयः अतिरिक्तो नास्ति। किंच प्रातिस्विकरूपैः या कथं भावाकाङ्क्षा सापि फलसम्बन्धोत्तरकालं। पुनः मूलं प्रति आगतम्। प्रातिस्विकरूपेण आकाङ्क्षा आगता आसीत्, सा आकाङ्क्षा कदा भवति? पृथक् पृथक् आकाङ्क्षा इति उक्तं खलु। सोमयागस्य कृते अग्निष्ठोमात् अतिदेशो भवति। अतिदेशः कदा भवति? प्रातिस्विकरूपेण वा स्वीकरोतु, समूहरूपेण वा स्वीकरोतु, कदा? निर्णयानन्तरं। यदा वाक्यार्थस्य निर्णयो भवति, साध्याकाङ्क्षा साधनाकाङ्क्षा पूरिता भवति, तदा एव अतिदेशविचारः। किंच प्रातिस्विकरूपैः या कथं भावाकाङ्क्षा, कथं भावाकाङ्क्षा नाम किं, केन, कथम् इति कर्तव्यताकाङ्क्षा, इति कर्तव्यताकाङ्क्षा सा अपि फलसम्बन्धोत्तरकालं। तद्वा पूर्वं किम् उक्तं? समुग्धाकारेण उक्तं, राजसूयत्वेन रूपेण उक्तं। राजसूयपदस्य यदा अर्थनिर्णयो भवति तदानीमेव अनन्तरम् अतिदेशः इत्युक्तम्। इदानीं पृथक् इति सः उक्तवान् पूर्वपक्षी, पृथक् पृथक् आकाङ्क्षां स्वीकुर्मः इति। तद्वा स्वीक्रियतां। किमस्ति? यदा फलसम्बन्धः भवति तदनन्तरमेव अतिदेशः। अतिदेशः तर्हि कदा? पदार्थनिर्णये सति, पदार्थनिर्णयानन्तरं
राजसूयत्वेन च फलसम्बन्धः स च राजसूयत्वेन न तु प्रातिस्विकरूपैः। फलसम्बन्धः कथं भवति? फलसम्बन्धः राजसूयत्वेन रूपेण भवति, पृथक् पृथक् फलसम्बन्धो नास्ति। किमर्थं? वाक्यं किम्? अधिकारवाक्यं किम्? अभिषेचनीयेन स्वराज्यकामो यजेत इत्यादिकमस्ति। पशुयागेन स्वराज्यकामो यजेत इत्यादिकमस्ति वा? नास्ति। राजा राजसूयेन स्वराज्यकामो यजेत वाक्यम्, अधिकारवाक्यं। तर्हि फलसम्बन्धः केन साकं भवति? राजसूयत्वेन रूपेण भवति, पार्थक्येन फलसम्बन्धो, पृथक् पृथक् फलसम्बन्धो। स च नाम फलसम्बन्धः, फलेन साकं सम्बन्धः, सः इति पदेन स्वीकर्तव्यं। स च राजसूयत्वेन न तु प्रातिस्विकरूपैः, पृथक् पृथक् फलसम्बन्धो क्रियते, राजसूयत्वेन रूपेण स्वीक्रियते। नाम सम्मुग्धस्य फलं, समूहस्य फलं। राजसूयत्वेन च फलसम्बन्धे उत्पन्नायाः कथं भावाकाङ्क्षायाः विदेवनादिभिः शान्तेः अतिदेशकल्पनम् एव न स्यात्। राजसूयत्वेन किं जातं? फलसम्बन्धे राजसूयत्वेन रूपेण फलसम्बन्धो जातः, एवमेव कर्तव्यम् इत्युक्ते। उत्पन्नायाः कथं भावाकाङ्क्षायाः, अनन्तरमेव कथं भावाकाङ्क्षा राजसूययागस्य नाम समूहस्य। विदेवनादिभिः शान्तेः, विदेवनादीनाम् अन्वयः क्रियते। राजसूयत्वेन रूपेण यदा आकाङ्क्षा भवति तदा विदेवनादीनाम् अन्वयः शान्तेः अतिदेशकल्पनमेव न स्यात्। यदि राजसूयत्वेन रूपेण स्वीकुर्मः तदा किं भवति? अतिदेशस्य प्राप्तिरेव न स्यात्। किमर्थं? प्रातिस्विकरूपेण अन्वयः नास्ति इति स्वीकुर्मः, राजसूयत्वेन रूपेण अन्वयः इति स्वीकुर्मः। राजसूयत्वेन आकाङ्क्षा आसीत्, तर्हि किम्? अग्निष्ठोमात् नागतं, यतोहि राजसूय इत्युक्ते समूहः खलु। पूर्वं दर्वीहोमस्य उदाहरणं दत्तं। दर्वीहोमस्य वैलक्षण्यं किम्? दर्वीहोमस्य यागत्वमपि नास्ति, होमत्वमपि नास्ति खलु। पर्टिक्युलर् इदमेव इति वक्तुं न शक्यते। साक्षात् होमः, केवलं होमः, केवलं यागः इति वक्तुं। दर्वीहोमस्य यागत्वमपि नास्ति, होमत्वमपि नास्ति, तर्हि कस्मात् अतिदेशः? होमात् अतिदेशो वा? होमत्वं नास्ति। यागात् अतिदेशो वा? यागत्वं नास्ति। तर्हि कस्मात् अतिदेशः इत्युक्ते अतिदेशो नास्ति इत्युक्ते। एवं राजसूयत्वेन रूपेण स्वीकुर्मः, सर्वेषां यागानाम् इष्टीत्यादीनां समूहः, तर्हि दर्शपूर्णमासाभ्याम् अतिदेशो वा? अग्निशोमीयात् अतिदेशो वा? अग्निष्ठोमात् अतिदेशो वा? ज्ञायते खलु। राजसूयत्वेन च फलसम्बन्धे उत्पन्नायाः कथं भावाकाङ्क्षा विदेवनादिभिः शान्तेः अतिदेशकल्पनमेव न स्यात्। तर्हि किं कुर्मः? विदेवनादीनाम् अन्वयं कुर्मः। राजसूयत्वेन यदा आकाङ्क्षा भवति, राजसूयस्य प्रकृतिः का इति वक्तुं न शक्यते। किमर्थं? पार्थक्येन न स्वीक्रियते। राजसूयः नाम समूहः, समूहस्य रूपा एव प्रकृतिः। तादृशसमूहः नास्ति दर्वीहोमवत् खलु। तर्हि किं? पार्थक्येन तु न स्वीकुर्मः इत्युक्तं। समूहरूपः प्रकृतिर्नास्ति, प्रधानस्य आकाङ्क्षा अस्ति, तर्हि किं कुर्मः? विदेवनादीनामेव अन्वयं कुर्मः। विदेवनादीनां प्रधानेन साकम् अन्वयं कुर्मः, तदा किं भवति इत्युक्ते उभयाकाङ्क्षा खलु। पुनः अतिदेशकल्पनमपि न भवति। किमर्थम्? आकाङ्क्षा शान्ता। अतिदेशः कदा कल्प्यते? प्रधानस्य यदा आकाङ्क्षा भवति तदानीमेव अतिदेशकल्पना। यतोहि तत्र प्रकरणे, विकृतिप्रकरणे अङ्गानां पठनं नास्ति इति खलु। परीक्षालेखनसन्दर्भे किं कुर्मः? कदाचित् किं लेखनी विस्मृता इति चिन्त्यते, लेखनीयं विस्मृतं, तदा किं कुर्मः? अन्यस्य पार्श्वे बहु अस्ति चेत् तस्य अतिदेशं कुर्मः, स्वीकुर्मः। तस्मात् सः प्रकृतिः, सः पुरुषः प्रकृतिर्भवति खलु, तस्मात् स्वीकुर्मः। यत्र नास्ति तत् स्वीकुर्मः। अत्र तु किमस्ति? अस्ति चेत् न स्वीकुर्मः। अत्र पार्श्वे विदेवनादिकम् अस्ति, तर्हि अतिदेशं न कल्पयामः। किमर्थं? पार्श्वे एव अस्ति। लेखनी अस्ति चेत् अस्माकं पार्श्वे वयम् अन्यस्य लेखनीं न स्वीकुर्मः, आकाङ्क्षा शान्ता।
अतिदेशकल्पनमेव न स्यात्, अतिदेशस्य कल्पना एव न भवितुम् अर्हति। यदि हि सामान्यरूपेण प्रातिस्विकरूपेण च फलसम्बन्धविधायी वाक्यद्वयं भवेत् तदा युज्येत। तर्हि वाक्यद्वय फलसम्बन्धः कथं कर्तव्यः? राजसूयत्वेन फलसम्बन्धः इत्युक्तं, प्रातिस्विकरूपेण नास्ति। परन्तु राजसूयत्वेन फलसम्बन्धः स्वीक्रियते, राजसूयत्वेन यदा आकाङ्क्षा इति उच्यते तदा विदेवनादीनाम् अन्वयः अतिदेशो न भवति। अतिदेशस्य अपेक्षा अस्ति। किमर्थम् अपेक्षा? केवलम् अभिषेचनीय यागस्य नाम राजसूयः इति वक्तुं पूर्वपक्षिणां मते, खलु? केवलम् अभिषेचनीय यागः सोमयागः, राजसूययागः, खलु? सोमयागः एव राजसूययागः इति वक्तुम् अतिदेशस्य अपेक्षा अस्ति पूर्वपक्षिणां कृते, खलु? तदा किम् अपेक्षते? वाक्यद्वयम् अपेक्षते। राजसूयत्वेन फलसम्बन्धः, एवं पार्थक्येन फलसम्बन्धः। सामान्यरूपेण प्रातिस्विकरूपेण च फलसम्बन्धविधायी वाक्यद्वयं भवेत्। वाक्यद्वयस्य अपेक्षा अस्ति। राजा राजसूयेन स्वराज्यकामो यजेत इति एकं वाक्यं फलसम्बन्धबोधकम्। एवं तदेकं पार्थक्येन फलसम्बन्धबोधकानि बहूनि वाक्यानि। किमर्थं? बहवः यागाः सन्ति, ते सन्ति, सोमयागाः सन्ति, पशुयागाः सन्ति, बहवः सन्ति। पार्थक्येन फलसम्बन्धबोधनार्थं बहूनि वाक्यानि, राजसूयत्वेन बोधनार्थम् एकं वाक्यं तु अस्ति। बहूनाम् अपेक्षा अस्ति। तादृशवाक्यमस्ति वा इत्युक्ते अत्र किमस्ति? वाक्यद्वयम् इत्युक्तं। वाक्यद्वयं नाम एकं वाक्यं राजसूयवाक्यम्, अन्येन वाक्येन किं स्वीकर्तव्यं? समूहरूपेण स्वीकर्तव्यं, दर्शपूर्णमासपदवत्। बहवः यागाः सन्ति, सर्वेषां फलसम्बन्धः वक्तव्यः, बहूनि वाक्यानि अपेक्षन्ते, परन्तु वाक्यद्वयम् इत्युक्तं ग्रन्थे, नाम समूहः स्वीकर्तव्यः। सर्वेषां बहु अधिकारवाक्यानाम् एकः समूहः एकं जातं। राजा राजसूयेन स्वराज्यकामो यजेत इति एकं वाक्यं, वाक्यद्वयं मिलित्वा वाक्यद्वयम् इत्युक्तं। वाक्यद्वयं भवेत् तदा युज्येत अपि आकाङ्क्षाद्वयानुसारेण विदेवनादीनाम् आतिदेशिकानां च अंगानां सम्बन्धः। इदानीं द्विवारं फलसम्बन्धः, पृथक् पृथक् सम्बन्धः, सम्मुग्धाकारेण सम्बन्धः द्विवारं जातं, खलु? अनन्तरम् आकाङ्क्षापि द्वेधा भवति इति वक्तव्यं। पार्थक्येनापि एका आकाङ्क्षा, सम्मुग्धाकारेण एका आकाङ्क्षा। वस्तुतः सम्मुग्धाकारेण अस्ति, इदानीं चलति। आकाङ्क्षाद्वयानुसारेण विदेवनादीनाम् अन्वयः कदा? यदा राजसूयत्वेन आकाङ्क्षा भवति तदा विदेवनादीनाम् अन्वयः, यदा पार्थक्येन आकाङ्क्षा भवति तदा अतिदेशात् आगतानां सम्बन्धः, यानां सम्बन्धः इति द्विवारं सम्बन्धः। न तु तदस्ति, एवम् आकाङ्क्षाद्वयं नास्ति, खलु? राजसूयत्वेन आकाङ्क्षा, अनन्तरं पार्थक्येन आकाङ्क्षा इति आकाङ्क्षाद्वयं नास्ति। लोके भवति अस्माकं, वयं पृथक् पृच्छामः, एतदपि यच्छतु, परन्तु शास्त्रे नास्ति। तस्मात् प्राकृतैः धर्मैः नैराकाङ्क्षात् न विदेवनादीनां प्रकरणं विनियोजकम् इति चेत् पुनः प्रश्नः, किं मध्ये उक्तं प्रकरणं भवति इति? प्रधानस्य आकाङ्क्षा अस्ति राजसूयत्वेन रूपेण विदेवनादीनां, तदपि नास्ति। किमर्थं? तस्मात् प्राकृतैः धर्मैः नैराकाङ्क्षा। पूर्वमुक्तं प्रकृतितः धर्माः आगताः, आकाङ्क्षा शान्ता, प्रधानस्य आकाङ्क्षा शान्ता। तस्मात् प्राकृतैः धर्मैः नैराकाङ्क्षात् न विदेवनादीनां प्रकरणं विदेवनादीनां, विदेवनं नाम अक्षैर्दीव्यते इत्यादि, खलु? तेषाम् अन्वयः प्रकरणप्रमाणेन न, तेषाम् अङ्गत्वं प्रकरणेन न ज्ञायते। भवता प्रकरणस्य उदाहरणं दत्तं, स्थानस्य उदाहरणं भवति, पुनः समाधानं दीयते। किमिति? अग्रे गम्यताम्। अत्र तर्हि प्रकरणं प्रमाणं कथं भवति इत्युक्ते, यः यथा सन्दंशः दृष्टः प्रयाजस्य स्थाने, अनन्तरं तद् अतिरिक्तस्थानेपि सन्दंशः दृष्टः, एकं सन्दंशस्थाने, अपरं कुत्र दृष्टं? सन्दंशः प्रदर्शितः आसीत्। प्रकरणस्य तृतीयम् उदाहरणं दत्तं। प्राकृताङ्गम् अनूद्य
यत्र किञ्चिदङ्गं विहितं पुनः प्राकृतङ्गम् अनुद्य यत्र तृतीयमङ्गं विहितं मध्ये आमनमस्य देवाः इति तिस्राहुतिर्जुहोति इति वाक्यं दत्तं। तृतीयम् उदाहरणं तत्रापि प्रकरणम् इत्युक्ते सन्दंशः भवति इति खलु। प्राकृताङ्गानुवादेन विद्यमानयोः अङ्गयोः मध्ये पतितत्वेपि सन्दंशो भवति, सन्दंशेन प्रकरणं भवति इत्युक्ते। तद्वदेव अत्रापि किमस्ति तर्हि किम् उभयाकाङ्क्षारूपप्रमाणेन नास्ति अत्र प्रकरणं, स्थानापेक्षया प्रकरणम् इत्युक्तं, परन्तु उभयाकाङ्क्षारूपप्रमाणेन, उभयाकाङ्क्षा नाम साक्षात् उभयाकाङ्क्षा नास्ति, तर्हि कथं सन्दंशरूपेण वक्तव्यं। दर्शपूर्णमासप्रयाजयोः यादृशी आकाङ्क्षा यादृशं प्रकरणं तथा नास्ति। इदानीम् अभिक्रमण प्रयाजानां यथा प्रकरणं जातं तादृशं प्रकरणम् अत्र अवगतं वा। प्रयाज दर्शपूर्णमासयोः उभयाकाङ्क्षा अस्ति साक्षात् खलु, प्रधानविषये एकत्र आकाङ्क्षा, अङ्गविषये एकत्र आकाङ्क्षा खलु, परन्तु प्रयाजानां तु आकाङ्क्षा शान्ता खलु। तथापि मध्ये अभिक्रमणं पठितम् इत्यतः तत्रापि प्रकरणम् इत्युक्ते सन्दंश मध्ये पतितत् तद्वद् अत्रापि प्रकरणं भवति, उभयाकाङ्क्षा भवति। कथं सत्यं, सत्यं नाम सत्यम् इति पदस्य प्रयोगः कदा क्रियते? अर्धांशम् अङ्गीकृत्य वदामः, अर्धस्वीकारे भवता यदुक्तं तत् समीचीनं, सम्पूर्णं अर्धांशेन समीचीनम् अर्धम् अङ्गीकृत्य उच्यते सत्यं। किम् अङ्गीकृतं तर्हि अत्र? प्राकृतैः धर्मैः निराकाङ्क्षत्वात् न विदेवनादीनां प्रकरणं विनियोजकम् इति पूर्वं वाक्यं। तदुपरि सत्यम् इति दत्तं, तर्हि कथं सत्यम् इति अर्धांशः कः स्वीकृतः? अर्धांशत्यागः कः? अर्धांश स्वीकारः कः? प्राकृतैः धर्मैः निराकाङ्क्षत्वम् इति स्वीकुर्मः, परन्तु प्रकरणं न भवति इति न स्वीकुर्मः, प्रकरणं भवति। कथं प्रकरणं? सत्यम्। अतः एव साम्प्रदायिकैः विदेवनादीनां सन्दंशः प्रदर्शितः। मया किमुक्तं? प्रकरणं प्रमाणम् इत्युक्तं। मदुक्तं सर्वं प्रमाणं वा? कदाचित् अन्यस्य संशयः स्यात्, तदा मया किं क्रियते? मया पार्श्वस्थः प्रदर्श्यते, अनेनापि एतदेव उक्तं खलु। साम्प्रदायिकाः सम्प्रदाये ये सन्ति, याज्ञिकाः ये सन्ति, शिष्टाः ये सन्ति, तैः एतत् स्वीकृतं, सन्दंशेन प्रकरणप्रमाणेन अङ्गम् इति स्वीकृतम् इति तेषां प्रदर्शनं कृतं। नाम मदुक्तमपि समीचीनं। साम्प्रदायिकैः विदेवनादीनां सन्दंशः, विदेवनादयः कुत्र पठिताः सन्ति? मध्ये पठिताः सन्ति खलु, अक्षैर्दीव्यति इत्यादिकम्। आदौ किमस्ति? राजसूयाय हेना उत्पुनाति इति उत्पवनम् इत्यादिकं श्रुतं। प्रथमं राजसूयत्वेन राजसूयं प्रति अङ्गं श्रुतम्, अन्तेपि राजसूयमनुद्य किञ्चित् अङ्गं श्रुतं, तर्हि राजसूयं प्रति अङ्गद्वयं श्रुतम्, एतदपि राजसूयाङ्गम् एतदपि राजसूयाङ्गम्। किमर्थं? तत्र राजसूयपदमस्ति, वाक्यादिप्रमाणेन भवति, श्रुत्या वा लिङ्गेन वा, पूर्वं तथैव उक्तं खलु। अनन्तरं किं? मध्ये एकं पतितमस्ति विदेवनादिकं, तदपि सन्दंशो जातः, सन्दंशप्रमाणेन प्रकरणं भवति, उभयाकाङ्क्षा भवति, उभयाकाङ्क्षा। किमस्ति वाक्यं? राजसूयत्वपुरस्कारेण ये धर्माः विधीयन्ते राजसूयाय हेना उत्पुनाति इत्येवमादयः तन्मध्ये विदेवनादयः पठ्यन्ते। मध्ये पठितमस्ति, विदेवनादिकं मध्ये पठितं, मध्ये विहितं। पूर्वं किमुक्तम्? अन्ते किमुक्तं? राजसूयत्वपुरस्कारेण, राजसूययागं पुरस्कृत्य, राजसूययागम् उद्दिश्य अधिकृत्य किं कृतं? ये धर्माः विधीयन्ते, धर्मः नाम अङ्गम्, अङ्गद्वयं विहितं राजसूयं पुरस्कृत्य। ब्लैक् वर्णः अस्ति खलु,
ये धर्माः विधीयन्ते राजसूयाय ह्येना उत्पुनाति इति एकम् अङ्गं दर्शितं, तृतीयम् अङ्गमपि स्वीकर्तव्यम् इत्येवमादयः तन्मध्ये विदेवनादयः पठ्यन्ते, अतः ते सर्वे राजसूयाङ्गम्। एतत् त्रयमपि राजसूयं प्रति। प्रयाजानुवादेन विधीयमान धर्म मध्ये पठित प्रयाजांग अभिक्रमणवत् दृष्टान्तः प्रदर्शितः। किं प्रयाजानुवादेन विधीयमानयोः धर्मयोः मध्ये छन्दोंशस्य लक्षणं किमुक्तम्? एकाङ्गानुवादेन विधीयमानयोः अङ्गयोः अन्तराले पठितत्वम्। अन्तराले मध्ये, तयोर्मध्ये एकम् अङ्गम् अनूद्य यद् अङ्गद्वयं विहितं तन्मध्ये प्रयाजरूपम् एकम् अङ्गम् अनूद्य समानयते इत्यादिना अङ्गद्वयं विहितं, तन्मध्ये पठितमस्ति अभिक्रमणम्, अभिक्रामं जुहोति। अतः तत्पठितं किं पठितं प्रयाजादिकम् अङ्गम् अभिक्रमणवत्, प्रयाजाङ्ग अभिक्रमणवत्, प्रयाजस्य अङ्गं यत् अभिक्रमणं तद्वत् खलु। नाम सन्दंशेन ज्ञायते, अङ्गत्वं ज्ञायते। तस्मात् युक्तमुक्तं विदेवनादीनां प्रकरणात् राजसूयाङ्गत्वं। बहुधा प्रश्नः कृतः खलु, राजसूयस्य अङ्गं कथम्, उभयाकाङ्क्षा नास्ति खलु, पार्थक्येन अस्ति वा राजसूयत्वेन अस्ति वा इति बहुधा पृष्टं। तस्य समाधानं दीयते, तस्माद् युक्तमुक्तं, पूर्वं यदुक्तमस्ति तत् सर्वं युक्तं, योग्यं, समीचीनमेव उक्तं। किमर्थं, किमुक्तं? विदेवनादीनां प्रकरणात् राजसूयाङ्गत्वं, विदेवनादिकं प्रकरणप्रमाणेन राजसूयं प्रति अङ्गम्। अत्रापि षष्ठीत्वम् अस्ति। विदेवनादीनां राजसूयाङ्गत्वं किं कर्तव्यं? प्रथमायां परिवर्तनीयं, विदेवनादीनाम् इत्यस्ति, विदेवनादिकं, विदेवनादिकं राजसूयाङ्गत्वम् इति त्वम् अस्ति, कर्तव्यं राजसूयं प्रति अङ्गम्, विदेवनादिकं राजसूयं प्रति अङ्गम्। राजसूयः अन्यदङ्गं चेत् एतद् अतिरिक्तं किं? राजसूयः अङ्गी, एतत् एकम् अङ्गं चेत् अतिरिक्तम् अङ्गी, तर्हि राजसूयः अङ्गी, विदेवनम् अङ्गं, प्रमाणं किं? प्रकरणं। तर्हि स्थानप्रमाणेन विनियोगो न जातः, प्रकरणप्रमाणेनैव विनियोगः। तत्सिद्धं प्रकरणस्य स्थानात् बलीयस्त्वं। तर्हि एतावता किं जातं? प्रकरणापेक्षया स्थानं दुर्बलं, स्थानापेक्षया प्रकरणं प्रबलम्। एतत् उदाहरणं प्रदर्श्य एतत् सर्वं प्रतिपादितम्। एतावदलं वा? अत्र समापयामि। धन्यवादाः। प्रथमं भीतिः आसीत्, अस्माभिः न्यायप्रकाशः अधिकारविद्यन्तं पाठनीये, परन्तु अधुना तृप्तिः जाता, अतः दिनचतुष्टये सर्वं समाप्यते। अत्र प्रकरणविषयकविचारः अद्भुतरूपेण समाप्तः भवति। सायङ्काले स्थानप्रमाणं भविष्यति, अवश्यं सर्वे आगच्छन्तु। यतः स्थानप्रमाणस्य एकाङ्क्षागणितत्वमेव उभयाकाङ्क्षागणितत्वं नास्ति इति निरूपितं खलु, तत् पुनः सम्यक् एतैः निरूप्यते। तदपि अत्र चित्रप्रदर्शनरूपेण भवति इति अस्माकं सन्तोषाय भवति। धन्यवादाः। अधुना शान्तिपाठः। हरिः ॐ। सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति।
हरिः ॐ छायापत्रं भवति स्वीकृत्य गच्छतु।